ॐ श्रौत्रार्हन्ति चणैर्वण्णैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अष्टषष्टितमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। अस्मिन् पाठे अस्माभिः सर्वादौ गत्याक्षेपार्थे तत्र मघिधातोः रूपाणि पठितानि। तदनन्तरं राघ्र लाघ्र द्राघ्र एते रुदितः धातवः सामर्थ्यार्थे पठिताः। एवं खलु। तदनन्तरं तत्र श्लाघ्रकत्थने इत्यस्मिन् अर्थे धातुः पठितः। कत्थनं नाम श्लाघा इति। तदनन्तरं पुनः परस्मैपदिनः धातवः अस्माभिः केचन पठिताः। तत्र षोडशोत्तरशततमः धातुः फक्कनीचैर्गतौ इति एकः पठितः। तदनन्तरं तकहसने, तकिकृच्छ्रजीवने, बुक्कभाषणे, कखहसने, ओखृराखृ इति च धातुद्वयं शोषणालमर्थयोः पठितं सम्यक्। ततः अग्रे अस्माभिः पठनीयम् अस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। फक्नीचैरित्यादि स्पष्टं प्रनिकखतीति शेषे विभाषा इत्यत्र अकखादाविति पर्युदासात् नेरणत्वं नेति भावः। ओखृ इति अलमर्थो भूषणक्रिया पर्याप्तिः वारणं वा ओखति ओखाञ्चकार इति एते नाम इमाः पङ्क्तयः तत्र पठिताः। राखृ इति धातोः अपि रूपाणि अस्माभिः उक्तानि। तत्र शोषणालमर्थयोः इतोपि अग्रे लाखृ द्राखृ ध्राखृ एते धातवः वर्तन्ते। एतेषामपि रूपाणि अस्माभिः इदानीमग्रे पठिष्यन्ते। एतावान् विषयः अस्माभिः गते अष्टषष्टितमे पाठे पठितः। अधुना अस्माकं क्रमे तत्र भुवादिप्रकरणस्यास्य नवषष्टितमः पाठः अथवा 69तमः पाठः आरब्धो भवति। तत्र अग्रे धातुः अस्ति लाखृ इति शोषणालमर्थयोः। परस्मैपदिनः एते धातवः सन्ति इति वयं जानीमः। अतः तत्र अस्य धातोः रूपाणि तत्र लाखति, लाखतः, लाखन्ति एवं खलु। ततः लाखसि, लाखथः, लाखथ, लाखामि, लाखावः, लाखामः एवं रूपाणि अत्र ज्ञातव्यानि। लिट् लकारे तु तत्र ललाख इति ललाख, ललाखतुः, ललाखुः, ललाखिथ, ललाखथुः, ललाख एवं खलु। ललाख, ललाखिव, ललाखिम एवं खलु। ललाख, ललाखिव, ललाखिम एवं रीत्या लिटिरूपाणि सम्यगेव मया उक्तानि इति चिन्तयामि। अस्तु। ततः
तत्र लुटि लाखिता लाखितारो लाखितारः लाखितासि लाखितास्थः लाखितास्थः लाखितास्मि लाखितास्वः लाखितास्मः। लृट् लाखिष्यति लाखिष्यतः लाखिष्यन्ति लाखिष्यसि लाखिष्यतः लाखिष्यतः लाखिष्यामि लाखिष्यावः लाखिष्यामः। लोट लाखतु लाखतात लाखतां लाखन्तु लाख लाखतात लाखतं लाखत लाखानि लाखाव लाखामा। एवं किल। तदनन्तरं लङ् अलाखत् अलाखे अलाखत् अलाखताम् अलाखन् अलाखः अलाखत्तम् अलाखत अलाखम् अलाखाव अलाखाम। विधिलिङ् लाखेत लाखेतां लाखेयुः लाखेः लाखेतं लाखेत लाखे लाखेयं लाखेव लाखेम। मध्यमपुरुषः मया सम्यक् उक्तः खलु। लाखेः लाखेतं लाखेत। सम्यक् अस्तु। अग्रे शीर्लिङ्गे लाख्यात् लाख्यास्तां लाख्यासुः लाख्याः लाख्यास्तं लाख्यास्त लाख्यासं लाख्यास्व लाख्यास्म। ततः लुङि अलाखीत् अलाखिष्टाम् अलाखिषुः अलाखिः अलाखिष्टम् अलाखिष्ट अलाखिषम् अलाखिष्व अलाखिष्म। ततः लृङ् अलाखिष्यत् अलाखिष्यताम् अलाखिष्यन् अलाखिष्यः अलाखिष्यतम् अलाखिष्यत अलाखिष्यः अलाखिष्याव अलाखिष्याम। एवं लाखृधातोः रूपाणि। समीचीनम्। इति त्रयोविंशत्युत्तरशततमः धातुः। एवं किल। इदानीं चतुर्विंशत्युत्तरशततमः धातुः द्राखृ इति। कथं रूपाणि? द्राखति द्राखतः द्राखन्ति द्राखसि द्राखथः द्राखथ द्राखामि द्राखावः द्राखामः। लटि दद्राख दद्राखतुः दद्राखुः दद्राखिव दद्राखथुः दद्राख दद्राख दद्रा नाम उत्तमपुरुषे दद्राख दद्राखिव दद्राखिमा। एवं रूपाणि। सम्यक्। णलुत्तमो वा इति तु अत्र भवति चेदपि व्यत्यासो नास्ति। यतोहि उपधायां तु आकारः अस्ति। अस्तु। अग्रे लुट्लकारः द्राखिता द्राखितारो द्राखितारः द्राखितासि द्राखितास्थः द्राखितास्थ द्राखितास्मि द्राखितास्वः द्राखितास्मः। लृट्लकारः द्राखिष्यति द्राखिष्यतः द्राखिष्यन्ति द्राखिष्यसि द्राखिष्यतः द्राखिष्यथ द्राखिष्यामि द्राखिष्यावः द्राखिष्यामः। ततः लोट्लकारः द्राखतु द्राखतां द्राखतु द्राखतात द्राखतां द्राखन्तु द्राख द्राखतात द्राखतं द्राखत द्राखानि द्राखाव द्राखाम। द्राखानि दरखानि णत्वं भवति वा? भवति खलु। द्राखाणि इति वक्तव्यं खलु। यतोहि रेफानन्तरम् आ अस्ति तदनन्तरं ख अस्ति तदनन्तरम् आ अस्ति। अतः एते तु सर्वेपि अट्कुवाङ्मं व्यवायेपि इत्यत्र अन्तर्भवन्ति खलु। अतः द्राखाणि इति वक्तव्यं लोटि उत्तमपुरुषस्य एकवचने। सम्यक्। अग्रे लङ्लकारः अद्राखत् अद्राखताम् अद्राखन् अद्राखः अद्राखतम् अद्राखत अद्राखम् अद्राखाव अद्राखाम। सम्यक्। एवम् अग्रे तत्र लिङ्लकारः एवं खलु। विधिलिङ्लकारः द्राखेत द्राखेतां द्राखेरन् द्राखेः द्राखेथां द्राखेध्वं द्राखे द्राखा द्राखेय मध्यमपुरुषः कथं? द्राखेः द्राखेतं द्राखेत उत्तमपुरुषः द्राखे द्राखेयं द्राखेव द्राखेम। सम्यक्। तदनन्तरम् आशीर्लिङ्लकारः द्राख्यात् द्राख्यास्तां द्राख्यासुः द्राख्याः द्राख्यास्तं द्राख्यास्त द्राख्याः द्राख्यासं द्राख्यास्व द्राख्यास्म। लुङ्लकारः अद्राखीत् अद्राखिष्टाम् अद्राखिषु अद्राखीः एवं खलु। अद्राखीः अद्राखिष्टम् अद्राखिष्ट अद्राखिषम् अद्राखिष्व अद्राखिष्म। सम्यक्।
लृङ् अद्राखिष्यत अद्राखिष्यताम् अद्राखिष्यन्त अद्राखिष्यन् अद्राखिष्यः अद्राखिष्यताम् अद्राखिष्यन् मध्यमपुरुषः पुनः उच्यते मया अद्राखिष्यः अद्राखिष्यतम् अद्राखिष्यत उत्तमपुरुषः अद्राखिष्यम् अद्राखिष्यत अद्राखिष्याव अद्राखिष्याम सम्यक्। अग्रे अस्ति ध्राखृधातुः तस्यापि एवमेव रूपाणि धकारस्य भेदः वर्तते वदामः एकवारं ध्राखति ध्राखतः ध्राखन्ति ध्राखसि ध्राखतः ध्राखथ ध्राखामि ध्राखावः ध्राखामः सम्यक्। लोट् दद्राख इति भविष्यति दद्राख नैव दध्राख इति यतो धकारः अस्ति दध्राख अभ्यासस्य तु जष्टुं भविष्यति अभ्यासे चर्चा इत्यनेन दद्राख दध्राख दध्राखथुः दध्राखुः दध्राखिथ दध्राखथुः दध्राख दध्राख दध्राखिव दध्राखिम इति लिटः रूपाणि। लुटि ध्राखिता ध्राखितारौ ध्राखितारः ध्राखितासे ध्राखितारः तदनन्तरं ध्राखितासि ध्राखितास्थः ध्राखितास्था ध्राखितास्मि ध्राखितास्वः ध्राखितास्मः तदनन्तरं ध्राखिष्यति ध्राखिष्यथः नाम लृट्लकारः ध्राखिष्यति ध्राखिष्यथः ध्राखिष्यन्ति ध्राखिष्यसि ध्राखिष्यथः ध्राखिष्यथ ध्राखिष्यामि ध्राखिष्यावः ध्राखिष्यामः। ततः लोट् ध्राखतु ध्राखतां ध्राखतात् ध्राखतां ध्राखन्तु ध्राख ध्राखतां ध्राखतात् ध्राखतं ध्राखत ध्राखाणि अत्रापि णत्वं भवेत् खलु ध्राखाणि ध्राखाव ध्राखाम लङ् अध्राखथ अध्राखथां नैव अध्राखता अध्राखताम् क्षन्तव्य अध्राखत् इति त इति न त् इति इतश्च इकारलोपः भवति तकारः एव अन्ते श्रूयते अध्राखत् अध्राखताम् अध्राखन् अध्राखः अध्राखथम् अध्राखतम् अध्राखत अध्राखम् अध्राखाव अध्राखाम लिङ् ध्राखेत् ध्राखेत् ध्राखेतां ध्राखेरन् ध्राखेयुः ध्राखेः ध्राखेतं ध्राखेत ध्राखेयं ध्राखेव ध्राखेम एवं खलु आशीर्लिङ् ध्राख्यात् ध्राख्यास्तां ध्राख्यासुः ध्राख्याः ध्राख्यास्तं ध्राख्यास्त ध्राख्यासं ध्राख्यास्व ध्राख्यास्म सम्यक्। तदनन्तरं लुङ् भवति अध्राखिष्ट एवं खलु अध्राखिष्ट नैव अध्राखीत् अध्राखिष्टाम् अध्राखिषुः अध्राखीः अध्राखिष्टम् सत्यम् अध्राखिष्टम् अध्राखिष्ट अध्राखिषि नैव अध्राखिषम् अध्राखिष्व अध्राखिष्म सम्यक् लृङ् अध्राखिष्यत् अध्राखिष्यताम् अध्राखिष्यन् अध्राखिष्यः अध्राखिष्यतम् अध्राखिष्यत अध्राखिष्यम् अध्राखिष्याव अध्राखिष्याम सम्यक् इति शोषणालमर्थयोः एतद् धातुत्रयम् अपि अस्माभिः पठितम्। अत्र ओखृराखृ इति तु गतपाठे अस्माभिः पठितमासीत् नाम शोषणालमर्थयोः सम्यक्। अग्रे ओखति ओखाञ्चकार इति सर्वं पूर्वम् उक्तम्। अग्रे अस्ति धातुद्वयं तत्र कथयति शाखृश्लाखृ व्याप्तौ व्याख्या तत्र कथयति श्लाघ्र इति चतुर्थान्तः
आत्मनेपदस्तु गतः एवं खलु। नाम तत्र भेदं दर्शयन् अस्ति। अपि च अत्र भवन्तः दोषं कदाचित् नावगच्छन्तु। दोषः नास्ति अत्र तु वस्तुतः स्थितिः एषा वर्तते इति। नाम तत्र पूर्वं यः पठितः सः तु चतुर्थान्तः नाम घकारान्तः भवति। अधुना च यः वर्तते सः खकारान्तः वर्तते इति भावः। सम्यक्। आं तर्हि तत्र वयम् आदौ शाखृधातोः रूपाणि साधयामः। उक्तमेव व्याप्त्यर्थे भवति। अतः तत्र उच्यते नाम रूपाणि कथयामः। तत्र मूले शाखति इति एकमेव रूपं दत्तं वर्तते। शाखति, शाखति, श्लाखति इत्यादीनि अन्यानि च रूपाणि अस्माभिः स्वयमेव साधनीयानि वर्तन्ते। कथयति शाखति, शाखतः, शाखन्ति। एषः न कथयति, वयं कथयन्तः स्मः। नाम सर्वेषां धातूनां वक्तव्यानि रूपाणि इति कृत्वा शाखति, शाखतः, शाखन्ति, शाखसि, शाखतः, शाखतः, शाखामि, शाखावः, शाखामः। लिट् शशाख, शशाखतुः, शशाखतुः, शशाकुः, शशाखिथ, शशाखथुः, शशाख, शशाख, शशाखिव, शशाखिम। सम्यक्। तदनन्तरं लिट् नैव लुट् शाखिता, शाखितारौ, शाखितारः, शाखितासि, शाखितास्थः, शाखितास्थ, शाखितास्मि, शाखितास्वः, शाखितास्मः। सम्यक्। लृट् शाखिष्यति, शाखिष्यतः, शाखिष्यन्ति, शाखिष्यसि, शाखिष्यथः, शाखिष्यथ, शाखिष्यामि, शाखिष्यावः, शाखिष्यामः। तदनन्तरं शाखतु, शाखतात्, शाखतां, शाखन्तु, शाख, शाखतात्, शाखतं, शाखत, शाखानि, शाखाव, शाखाम। सम्यक्। ततः लङ्लकारः अशाखत्, अशाखताम्, अशाखन्, अशाखः, अशाखतम्, अशाखत, अशाखा, अशाखम्, अशाखाव, अशाखाम। लिङ् शाखेत्, शाखेतां, शाखेयुः, शाखेः, शाखेतं, शाखेत, शाखेयं, शाखेव, शाखेम। अशिर्लिङ् शाख्यात्, शाख्यास्तां, शाख्यासुः, शाख्याः, शाख्यास्तं, शाख्यास्त, शाख्यासं, शाख्यास्व, शाख्यास्म। तदनन्तरं लुङ् अशाखीत्, अशाखिष्टाम्, अशाखिषुः, अशाखीः, अशाखिष्टम्, अशाखिष्ट, अशाखिषम्, अशाखिष्व, अशाखिष्म। सम्यक्। तदनन्तरं लृङ् अशाखिष्यत्, अशाखिष्यताम्, अशाखिष्यन्, अशाखिष्यः, अशाखिष्यतम्, अशाखिष्यत, अशाखिष्यम्, अशाखिष्याव, अशाखिष्याम। एवं शाखधातोः रूपाणि। इदानीम् अग्रे वर्तते धातुः श्लाघ्र इति। सोऽपि व्याप्त्यर्थे एव वर्तते। तर्हि कथं लटि रूपाणि श्लाघति, श्लाघतात्, श्लाघति, श्लाघतः, श्लाघन्ति, श्लाघसि, श्लाघथः, श्लाघथ, श्लाघामि, श्लाघावः, श्लाघामः। लिटि शश्लाघ, शश्लाघतुः, शश्लाघुः, शश्लाघिथ, शश्लाघथुः, शश्लाघ। उत्तमपुरुषे शश्लाघ, शश्लाघिव, शश्लाघिम। सम्यक्। तदनन्तरं लुट् लकारः श्लाघिता, श्लाघितारौ, श्लाघितारः, श्लाघितासि, श्लाघितास्थः, श्लाघितास्थ, श्लाघितास्मि, श्लाघितास्वः, श्लाघितास्मः। श्लाघितास्मि, श्लाघितास्वः, श्लाघितास्मः। सम्यक्। लृटि श्लाघिष्यति, श्लाघिष्यतः, श्लाघिष्यन्ति, श्लाघिष्यसि, श्लाघिष्यथः, श्लाघिष्यथ, श्लाघिष्यामि, श्लाघिष्यावः, श्लाघिष्यामः। सम्यक्। लोट् लकारे श्लाघतु, श्लाघतात्, श्लाघतां, श्लाघन्तु, श्लाघ, श्लाघतात्, श्लाघतं, श्लाघत, श्लाघानि, श्लाघाव, श्लाघाम। लङ्लकारे अश्लाघत्, अश्लाघताम्, अश्लाघन्, अश्लाघः, अश्लाघतम्, अश्लाघथ, एवं खलु। अश्लाघत्
एवम् अश्लाघता थ न त तस्तस्थमिवान्तान्तन्तामः सम्यक्। तदनन्तरम् अश्लाघम् अश्लाघाव अश्लाघामः। तदनन्तरं विधिलिङ्गकारे श्लाघेत् श्लाघेतां श्लाघेयुः श्लाघेः श्लाघेतं श्लाघेत श्लाघेयं श्लाघेव श्लाघेम। एवं खलु। आश्लिङ्गकारे श्लाघ्यात् श्लाघ्यास्तां श्लाघ्यासुः श्लाघ्याः श्लाघ्यास्तं श्लाघ्यास्ता श्लाघ्यासं श्लाघ्यास्व श्लाघ्यास्म। लुङ्लकारे अश्लाघीत् अश्लाघिषा नैव अश्लाघीत् अश्लाघिष्टाम् अश्लाघिषुः अश्लाघीः अश्लाघिष्टम् अश्लाघिष्ट अश्लाघिषम् अश्लाघिष्व अश्लाघिष्म। सम्यक्। लृङ्लकारे अश्लाघिष्यत् अश्लाघिष्यताम् अश्लाघिष्यन् अश्लाघिष्यः अश्लाघिष्यतम् अश्लाघिष्यत अश्लाघिष्यम् अश्लाघिष्याव अश्लाघिष्याम। सम्यक्। इति एते केचन धातवः नाम धातुद्वयं व्याप्त्यर्थे अत्र वर्तते। सम्यक्। अग्रे कथयति मूले न व्याख्याता इङ्गितं करोति उख उखीति पञ्चदशेति तत्र मूले पठनीयम्। उख उखी वख वखी मख मखी णख णखी रख रखी लख लखी इख इखी ईखी वल्ग रगी लगी अगी वगी मगी तगी त्वगी श्रगी श्लगी ईगी रीगी लीगी गत्यर्थाः द्वितीयान्ताः पञ्चदश। नाम अत्र आरम्भात् पञ्चदश नाम द्वितीयान्ताः पञ्चदश एषु वर्तन्ते। नाम खकारान्ताः पश्यन्तु। उख इत्यतः आरभ्य उख उखि वख वखि मख मखि णख णखि रख रखि लख लखि इख इखि ईखि सत्यम्। एते पञ्चदश धातवः द्वितीयान्ताः नाम खकारान्ताः वर्तन्ते। सम्यक्। अग्रे कथयति तृतीयास्त्रयोदश। सम्यक्। तृतीयान्तास्त्रयोदश इति उक्तं खलु। व्याख्याता कथयन्नस्ति अधः ईखि इत्यन्ताः इति शेषः अस्तु। अग्रे कथयति त्रयोदश इति वल्गादयः इति शेषः। नाम वल्ग इत्यतः आरभ्य उक्तं खलु। नाम तृतीयान्त नाम क ख ग नाम कवर्गतृतीयान्ताः इत्यर्थः। अतः ते गकारान्ताः। ततः अग्रे त्रयोदश वर्तन्ते। वल्ग रगि लगि अगि वगि मगि तगि त्वगि श्रगि श्लगि इगि रिगि लिगि। एते ये अन्ये त्रयोदश वर्तन्ते ते च द्वितीयान्ताः वर्तन्ते। सन्ति सर्वेपि एते कीदृशाः गत्यर्थकाः। नाम एतेषाम् अर्थस्तु गतिः एव वर्तते इति भावः। सम्यक्। अग्रे उच्यते इह खान्तेषु रिख त्रख त्रिखि। व्याख्याता अपि किं कथयन्नस्ति तदपि पश्यामः। कथयति त्रयोदशेति नाम वल्गादयति शेषः तत्र इदित्वान्नुं नाम इदित्वान्नुं भवति सर्वत्रापि। आशीर्लिङ्गे नलोपाभावश्च नाम आशीर्लिङ्गे नलोपस्य अभावः नाम नलोपः तत्र न भवन्ति इति भावः। सम्यक्। नाम नलोपः तत्र न भवति इति भावः। अस्तु। कुतः? यतोहि अनिदिताम् इत्युक्तम्। अत्र तु इदित्वं वर्तते एव खलु। अतः। सम्यक्। ततः तत्र अग्रे किम् इत्युच्यते इति चेत् आम् पठन्ति इति व्याख्याता किमपि कथयन्नस्ति। नाम अग्रिमां पङ्क्तिं पश्यामः। कथयति मूले इह खान्तेषु रिख त्रख त्रिखि शिखि इत्यपि चतुरः केचित् पठन्ति। नाम तत्र एतान् धातूनपि केचन जनाः अत्र पठन्ति। कथयति तेषां मते खान्ताः 19 इति बोध्यं। नाम ये अत्र एतान् चतुरः रिखादीन् धातून् अपि पठन्ति तेषां मते तु अत्र
व्याख्याता कथयन् अस्ति नाम तेषां मते तु 19 भवन्ति अथवा 19 धातवः अत्र खकारान्ताः वर्तन्ते इति भावः। सम्यक्। तर्हि तत्र एतावद्विवरणं प्रदाय ततः परम् एकं रूपम् उच्यते तत्र ओखति इति। नाम एषु धातुषु नाम एषु गत्यर्थकेषु धातुषु प्रथमः यः धातुः वर्तते उख इति गत्यर्थकः एव यः वर्तते तस्य गत्यर्थकस्य धातोः तत्र उदाहरणं मूले एकं प्रस्तौति। एवं खलु किम् ओखति इति कथयति। अतः अत्रापि विशेषः वर्तते। सम्यक्। तत्र व्याख्याता कथयति शपि लघुपदगुणः नाम उख् इति धातोः शप् इति प्रत्ययः विकरणप्रत्ययः विधीयते। अतः तदेव उख् अ ति उख् अ तिप् इति सिद्धम्। तदनन्तरं लघुपदगुणः क्रियते नाम उख् इत्यत्र यः लघुवर्णः वर्तते उकारः उपधाभूतश्च तस्य गुणः विधीयते तस्य स्थाने ओकारः आगच्छति। अतः ओख अति ओखति इति रूपं तत्र सिद्धं भवति। सम्यक्। अतः तत्र रूपाणि उच्यन्ते ओखति ओखत्थः ओखति ओखतः ओखन्ति ओखसि ओखत्थः ओखथ ओखामि ओखावः ओखामः। सम्यक्। गत्यर्थकः एव अयं धातुः। अग्रे उच्यते शपि लघुपदगुणः इति तु अस्माभिः पठितमेव नाम ज्ञायते एव तत्र शपि परतः पुगन्तलघुपदस्य च इत्यनेन लघुपदस्य गुणः भवति इति भावः। सम्यक्। अतः ओखति इति क्रियापदं लटि सिद्ध्यति। णलि अत्र कश्चन विशेषः अस्ति। अपि च एषु गत्यर्थकेषु प्रथमः एषः धातुः उख् इति धातुः अत्र आरब्धः वर्तते इत्यपि स्मर्तव्यं वा न वा? अस्तु। अत्र कथयति लिटः विषये कथयति तत्र वर्तमाने नाम वर्तमानार्थे ओखति इति क्रियापदं मूले दृश्यते। अधुना लिटः विषये अग्रे विशेषः उच्यमानः वर्तते। उवोख इति रूपं साधनीयं वर्तते अस्माभिः। अतः तद्विषये पठनीयम् अस्ति। कथयति तत्र व्याख्याता लिटिणलः पित्वेन कित्वाभावात् प्राप्तस्यापि लघुपदगुणस्य द्विर्वचने चिति निषिद्धतया गुरुमत्वाभावात् आमभावे सति पूर्वं द्विवचने कृते हलादिशेषे पश्चाद्वर्णादाङ्गं बलिति परिभाषया अन्तरङ्गमपि सवर्णदीर्घं बाधित्वा लघुपदगुणे कृते ओख इति स्थिते उवर्णस्य यणि प्राप्ते नाम अग्रिमं सूत्रम् अत्र आरब्धव्यं वर्तते नाम लिट् लकारार्थं किं तद् अभ्यासस्यासवर्णे इति मूले यत् सूत्रं दृश्यमानम् एव वर्तते। परन्तु ततः पूर्वम् अत्र ये पक्षाः उपस्थापिताः सन्ति व्याख्यात्रा ते पक्षाः अस्माभिः इतोपि एकवारं सम्यक्तया पठित्वा दृढतया ज्ञातव्याः वर्तन्ते अन्यथा अग्रे अवगमनं न स्यात्। एवं खलु? तर्हि तत्र शपि नाम शप् परतः भवति यदा तदा तद् लघुपदगुणः नैव लिट् परतः यदा भवति तदा णलः पित्वेन कित्वाभावः नाम णल् तु पित् वर्तते अतः तस्य स्थाने कित्तु न भवति। प्राप्तस्यापि लघुपदगुणस्य नाम लघुपदगुणः यः प्राप्तः वर्तते केन तदेव पुगन्तलघुपदस्य च इत्यनेन कथयति द्विर्वचने चि इति नियमं निषिद्धतया। एवं खलु? द्विर्वचने चि इत्यनेन यदि सः इति नियमं पुरस्कृत्य यदि निषेधः तत्र उच्येत तर्हि उच्यते गुरुमत्वाभावात् तर्हि तदेव गुरुमत्वम् अस्य तत्र न भवति इति कृत्वा गुरुमत्वाभावात् आमभावः सति आमभावे सति पूर्वं द्वित्वे कृते
नाम आमः अभावः, नाम आमः अभावे सति पूर्वं द्वित्वं कृते, नाम पूर्वं यदि तत्र द्वित्वं क्रियेत, नाम क्रियते हलादिशेषे, हलादिशेषः नाम हलादिशेषः क्रियते, का स्थितिः लभ्यते? मूलतः यदि चिन्तयामः तर्हि धातुकः उक् अणल् उक् अ पित्वेन कित्वाभावात् प्राप्तस्य लघुपदगुणस्य गुरुवचने इत्यनेन निषेधः, तर्हि उक् अ इत्येव स्थितिः भवति। कथ्यते गुरुमत्वाभावात्, नाम गुरुत्वं तु अस्य नास्ति एव, नाम इजादेशश्च गुरुमतो निच्छः इत्यनेन यदि प्रकृतेः किमपि कार्यं यदि कर्तव्यं तर्हि तस्य सूत्रस्य प्रवृत्त्यर्थं तु एवं खलु आदेशः न स्यात्। एवं खलु, नाम लिटः पित्वेन कित्वाभावात्, नाम लिटः पित्वं वर्तते, पित्वात् कित्वाभावः वर्तते, कित्वात् कित्वं यदि अस्ति तर्हि, नाम कित्वं यदि नास्ति तर्हि लघुपदगुणादेशः यः वर्तते सः तत्र कथयति, तद्विषये एव कथयति। द्विर्वचने च इति निषिद्धतया गुरुमत्वाभावात्, नाम गुरुमत्वम् अस्य नास्ति, आमभावे सति पूर्वं द्वित्वे कृते, नाम पूर्वं द्वित्वं भवति, हलादिशेषः, द्वित्वानन्तरं का स्थितिः लभ्यते? उ उख् आ, एवं खलु। अग्रे उच्यते पश्चात् वारणादाङ्गं बलीयः इति परिभाषया अन्तरङ्गमपि सवर्णदीर्घं बाधित्वा लघुपदगुणैः कृते उ ओख् अ इति स्थिते। वदामि पुनः एकवारम् अत्र चिन्तनम् अपेक्षितं। स्थितिः अस्ति उख् णल्, एवं खलु, णल् पित् नास्ति, कित् नास्ति, पित्वं तस्य वर्तते, सम्यक् खलु। अतः प्राप्तस्यापि लघुपदगुणस्य द्विर्वचने च इति निषिद्धतया, नाम द्विर्वचने च इत्यनेन निषेधः भवति। कथ्यते गुरुमत्वाभावात्, नाम अस्य गुरुमत्वं न भवति, नाम यदि गुणः स्यात् तर्हि तु गुरुमत्वं भविष्यति, इजादित्वं च लप्स्यते, ततः आमः अनुप्रयोगः भविष्यति, एवं खलु। ओखाञ्चकार इति किमपि रूपम् अनिष्टं भविष्यति, सम्यक्। अतः प्रकृते आं तु न भवति, यतोहि द्विर्वचने इति तत्र उक्तं। द्विर्वचने इति च सूत्रम् अस्माभिः पूर्वं पठितमेव, द्वित्वनिमित्ते अचिपरे, एवं खलु। तद् अचः स्थाने यः आदेशः सः न भवति इत्येव खलु तस्य अर्थः दृष्टः। तत्र एधाञ्चक्रे इति रूपसाधनवेलायाम् अन्ते पठितमासीत् खलु। द्वित्वनिमित्ते अचिपरे अचः आदेशः न स्यात्, द्वित्वे कर्तव्ये, परन्तु द्वित्वे कर्तव्ये एव सा स्थितिः भवति इत्यपि स्मर्तव्यं। सा स्थितिः अत्र वर्तते एव, समीचीनम्। अतः कथयति पूर्वं द्वित्वे कृते, नाम प्रकृते आमभावे सति, नाम आं न भवति इति कृत्वा द्वित्वं भवति धातोः, का स्थितिः जायते? उख उख अ, कथयति हलादिशेषः, अर्थात् उ उख अ, उ उख अ इत्यवस्थायाम् अधुना सवर्णदीर्घः प्राप्तः भवति। अकस्सवर्णे दीर्घः द्वयोः उकारयोः स्थाने सवर्णदीर्घः यदि स्यात् तर्हि ऊख् अ, पुनः गुरुमत्वम् इजादित्वं च अस्य लब्धं भवति, पुनः अत्र आमः अनुप्रयोगः स्यात्, परन्तु तथा न भवति। कुतः? तत्र कारणम् उक्तमस्ति। वारणादाङ्गं बलीयः, नाम तत्र सवर्णदीर्घकार्यं यद् वर्तते तद् वर्णकार्यं, वर्णं निमित्तीकृत्य जायमानं कार्यं वारणं कार्यं तद् वर्तते। एषा परिभाषा अपि पूर्वं तत्र अस्माभिः चर्चिता एव अस्ति। वारणाद् आङ्गं बलीयः, नाम वारणं कार्यं यद् वर्तते सवर्णदीर्घादि तदपेक्षया आङ्गं नाम अङ्गाधिकारस्थं यत् कार्यं वर्तते तत् कार्यं बलीयः भवति इति। पुगन्तलघुपदस्य च इति यदिदं कार्यं वर्तते तच्च आङ्गं कार्यं वर्तते एव, यतोहि तत्र सप्तमाध्यायस्य तृतीयपादस्य षडशीतितमम् इदं सूत्रं भवति, अङ्गस्य इति अधिकारे अस्ति, सम्यक् कथयति। इति परिभाषया अन्तरङ्गमपि सवर्णदीर्घं बाधित्वा, नाम
वारणादाङ्गं बलीयः इति अन्तरङ्गस्यापि बाधं कृत्वा प्रवर्तते। सम्यक्। कथयति बाधित्वा लघुपदगुणे कृते, नाम लघुपदगुणः अत्र आदौ भवति। सम्यक्। का स्थितिः जायते? उ ओख् अ, नाम सवर्णदीर्घं प्रबाध्य लघुपदगुणः एव भवति। उ ओख् अ इति स्थिते। अधुना तर्हि का समस्या अस्ति? अधुना समस्या अस्ति उवर्णस्य यणि प्राप्तेः। अधुना अभ्यासभूतः यः उवर्णः वर्तते तस्य उवर्णस्य स्थाने यण प्राप्तः भवति। सम्यक्। इदानीं सः यण अत्र नापेक्षितः, यतोहि लक्ष्यं किम् अस्ति? लक्ष्यमस्ति अस्माकं उवोख इति। अतः तत्र यणि प्राप्ते कथयति, तत्र सूत्रम् उच्यते। किम्? अभ्यासस्यासवर्णे इति षष्ठं सूत्रं वर्तते। षष्ठाध्यायस्य चतुर्थपादस्य 870तमं सूत्रं वर्तते। एतेन तदेव उ इत्यस्य स्थाने उवङादेशः करिष्यते, वक्ष्यते। सः सूत्रार्थः कथं लभ्यते इति अधुना अस्माभिः अत्र पठनीयं वर्तते। सम्यक्। तत्र अभ्यासस्य इति एकं पदं भवति। षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। असवर्णे इति च सप्तम्यन्तं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र असवर्णे अत्र विग्रहः ज्ञेयः। न सवर्णे न सवर्णः असवर्णः तस्मिन् असवर्णे इति नञ्तत्पुरुषसमासः। व्याख्याता कथयति अचिष्णुधातु भ्रुवाङ् योर्यङौ इत्यतः अचीति, नाम ततः अचि इत्यस्य पदस्य अनुवर्तनं भवति। योर्यङौ इति च अनुवर्तते। योः इयङौ इत्यपि अनुवर्तते। सम्यक्। इश्च उश्च यु तयोः इति विग्रहः। नाम प्राक्तनप्रकरणेषु, प्राक्तनप्रकरणं नाम तत्र इदं सूत्रमस्माभिः शब्दाधिकारे पठ्यते। सम्यक्। अतः इश्च उश्च नाम इकारस्य उकारस्य च क्रमशः इयङ् अपि च उवङ् इति आदेशः भवति इति। सम्यक्। कथयति अभ्यासविशेषणमिदं तदन्तविधिः इति। तदाह इवर्णो वर्णान्तस्य मूल्यसूत्रार्थः द्रष्टव्यः। इवर्णो वर्णान्तस्य नाम इवर्णः यस्य अन्ते वर्तते तस्य, उवर्णः च यस्य वर्तन्ते तस्य, अभ्यासस्य तादृशः अभ्यासः यः इवर्णान्तः वर्तते उवर्णान्तः च वर्तते। एवं खलु? वा न वा? कथयति इवर्णो वर्णान्तस्य अभ्यासस्य इयङौ अङौ स्तः। तत्र तादृशः अभ्यासः नाम तत्र अत्र तु सद्यः उकारः एव लब्धः वर्तते। एवं खलु? कदाचित् तादृशः अभ्यासः लभ्येत यस्य अन्ते एषः उकारः स्यात्, अथवा तादृशः अभ्यासः लभ्येत यस्य अन्ते एषः इकारः स्यात्। प्रकृते तथा नास्ति। अतः व्यपदेशिवद्भावमादाय एषः उकारः अस्य अन्ते वर्तते इति तत्र अस्माभिः द्रष्टव्यं। सम्यक्। अग्रे उच्यते ङित्वात् अन्तादेशौ इति। एवं किल? नाम उवङ् इति तत्र ङित्वं भजते। तस्य ङकारस्य इतसंज्ञा भवति। अकार तत्र वकारोत्तरवर्ती यः अकारः वर्तते स तु तत्र उच्चारणार्थकः एव भवति। एवं खलु? अतः तत्र उव् इति भवति। अतः ङित्वात् अन्तावयवः नाम तत्र अयम् आदेशः अन्त्यस्य स्थाने भवति ङिच्च इति परिभाषां पुरस्कृत्य। परन्तु अत्र तदेव उ इत्येव अभ्यासत्वेन लब्धः वर्तते। अतः आदिः अपि सः अन्त्यः अपि सः, अतः तस्य स्थाने एव प्रकृते अयम् आदेशः भवति।
सम्यक्। तर्हि किम् आयातम्? उव् इति आयातं। व्याख्याता कथयति उवोख इति। तर्हि उव् ओख अ उवोख इति रूपम् अत्र सिद्धं भवति। समीचीनम्। अत्र असवर्णे अचि इत्यपि उक्तम् अस्ति खलु। असवर्णः अच् परतः कः वर्तते? असवर्णः अच् परतः अत्र भवति तत्र ओख् इत्यस्य ओकारः। सम्यक् इत्यस्ति। अतः उवोख् इति रूपं सिद्धं भवति। अग्रे कथयति व्याख्याता अचिष्णुधातु भ्रुवम् अपि च अग्रे प्रवेशादपि पूर्वम् इदं स्मर्तव्यम् एतावता अस्माभिः लिट्लकारस्य प्रकृते एकवचनस्य एव रूपं साधितं वर्तते। सम्यक्। प्रथमपुरुषस्य एकवचनमेव साधितं वर्तते। अग्रे उमङादेशः द्विवचने बहुवचने वा भविष्यति वा न वा एतस्मिन् विषये तु वयं पठन्तः स्मः। अचिरेण सा स्पष्टता अपि अस्माकं भविष्यति। एवं खलु कथयति अचिष्णुधातु भ्रुवान् योर्यौ इत्यस्य तु नात्र प्राप्तिः। नाम तस्य सूत्रस्य तु अत्र प्राप्तिः नास्ति। कुतः? अजादौ प्रत्यये परत एव तत्प्रवृत्तेः। नाम अजादिः प्रत्ययः यदा परतः भवति तदा एव तस्य प्रवृत्तिः भवति। एवं खलु। अभ्यासस्य अङ्गत्वाभावाच्च। नाम एकं तु अजादिप्रत्ययः परतः अपेक्षितः। अत्र तु अभ्यासात् परतः प्रत्ययः नास्ति। अभ्यासस्य नाम धातोः एव उत्तरखण्डत्वेन विद्यमानः ओख् इति भागः वर्तते। उ ओख् अ इत्यवस्थायां सः तु ओख् इति प्रत्ययत्वं न भजते। सम्यक्। अस्तु किं कथयति अजादौ प्रत्यये परतः एव तत्प्रवृत्तेः इत्येकं अभ्यासस्य अङ्गत्वाभावाच्च। अभ्यासः यः वर्तते तस्य अङ्गत्वञ्च नास्ति। यतोहि अचिष्णुधातु इत्यादिसूत्राय अङ्गत्वम् अपेक्षितं। केवलः अभ्यासः अङ्गत्वं न भजते। सम्यक्। इति कृत्वा अभ्यासस्यासवर्णे इति सूत्रम् अत्र पठितम्। इष इति धातु इत्यादि धातु पठनसमये इयेष एवं रीत्या रूपाणि इयङादेशस्य उदाहरणत्वेन अस्माभिः अग्रे पठिष्यन्ते। सद्यः उकारादिः धातुः उपस्थितः वर्तते। अतः तस्य एव अत्र प्रवृत्तिः भवति। सम्यक्। आम्। तर्हि ततः अग्रे कथयति ननु द्वित्वे कृते लघुपदगुणे सति खलु इजादिगुरुमत्वात् आम् स्यात् इत्यतः आह। तत्र तकारस्य लोपः जातः वर्तते। आम्। किं कथयति नाम ननु द्वित्वे कृते नाम द्वित्वं कृतं का स्थितिः जाता? लघुपदगुणे सति नाम द्वित्वे कृते लघुपदगुणः अपि कृतः। का स्थितिः जाता? उ ओख आ। सम्यक्। सति इजादि गुरुमत्वात् अ नाम लिटः स्थाने आगतः अथवा लिट् एव तत्र भवतु सद्यः। अस्तु कथयति इजादिगुरुमत्वात् नाम इदानीं द्वित्वं कृतं तदनन्तरं वा तस्य इजादित्वं वा अथवा गुरुमत्वं वा लब्धं खलु। क्वचिद् वा लब्धम् अभ्यासस्य नास्ति चेत् अभ्यासात् परतः विद्यमानस्य उत्तरखण्डस्य तु वर्तते एव खलु। द्वितीयस्य खण्डस्य तु वर्तते एव खलु। एवं खलु वदति इजादिगुरुमत्वात् आम् स्यात् नाम अधुना आम् अत्र भवेत् खलु न वा। अतः उवोखाञ्चक्रे उवोखाञ्चकार इत्यादीनि अपि रूपाणि स्युः खलु इति चेत् तथा न भवति। कुतः कथ्यते सन्निपाते इति मूल्योच्यते। सन्निपातपरिभाषया इजादेः इति आम् न इति। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति अस्माभिः पूर्वं पठितमेव अस्ति खलु। कथयति णलिपरे
विहितगुणसम्पन्नं अणलिपरतः तत्र पुगन्तलघुपदस्य च इत्यनेन गुणः विहितः खलु उख् इत्यस्य नाम उख् अ इत्यवस्थायाम् उख् इत्यस्य उकारस्य ओकारः खलु विहितः तर्हि विहितगुणसम्पन्नम् गुरुमत्वम् आश्रित्य तत्र इजादिगुरुमत्वं यद् वर्तते तदाश्रित्य आमं गुणः न प्रवर्तयति नाम आं यः वर्तते सः आं गुणं न प्रवर्तयति नैव तम् आमं गुणः न प्रवर्तयति नाम लघुपदगुणः यः वर्तते यस्य कारणात् अयं अत्र इजादित्वं गुरुमत्वं च लभ्यमानं वर्तते अतः तम् आमम् अयं गुणः न प्रवर्तयति इति तर्हि आमि सति धातोः णल्परकत्वव्याघातादिति भावः नाम व्याघातः सन्निपातव्याघातः जायते खलु तत्र तस्य विघातः खलु जायते किं णलपरकत्वं नश्यति इति भावः मध्ये आम एव व्यवधानं करिष्यते इति भावः यत्कारणेन अयं गुणः आगतः तत्परकत्वमेव न लप्स्यते इति स एव च अत्र विघातः वर्तते अयमेव व्याघातः वर्तते अतः सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य इत्यनेन कृतः गुणः आमं न प्रवर्तयति नाम आमः प्रवर्तकः अत्र न भवति इति भावः एवं खलु अतः आम् अत्र न शङ्क्यः सम्यक् इति सिद्धान्तम् उक्त्वा ततः कथयति ऊखतुः इति कथयति अपित्वेन कित्वात् लघुपदगुणाभावे नाम इदानीं द्विवचने तस् अस्ति तस्य स्थाने अतुस् इति प्रत्ययो भवति खलु उख् उख् अतुस् उख् अथुस् अतुस् दीर्घः ऊख् अतुस् ऊख् तुस् सस्य ऋत्वविसर्गः ऊखतुः इति भवति एवं खलु तत्र कथयति अपित्वेन कित्वात् नाम प्रकृते अस्य अपित्वं वर्तते एवं किल कस्य तसः स्थाने आगतस्य अतुसः तसः अपि अतुसः अपि केन भवति सः परस्मैपदानां णलतुसु स्थलतुर्णल्वमाः इत्यनेन भवति एवं खलु कथयति अपित्वेन कित्वात् लघुपदगुणाभावे नाम लघुपदगुणः एव तत्र न प्राप्तः भवति द्वित्वं क्रियते हलादिशेषे सवर्णपरकत्वात् नाम सवर्णपरकत्वं परतः लभ्यते यतो हि लघुपदगुणः न जातः वर्तते अतः असवर्णी परतः न भवति सवर्णी एव परतः भवति कः उकारः अभ्यासस्यासवर्ण इति इयङभावे नाम तर्हि अभ्यासस्यासवर्ण इत्यनेन यदि तत्र उवङ् कर्तव्यः अत्र इयङभावे इति उक्तवान् खलु एषः तन्न युज्यते उवङाभावे इति वक्तव्यं तद्भ्रान्त्या लिखितम् इय इत्यस्य स्थाने उव इति कुर्वन्तु सम्यक् यतो हि उदाहरणम् उवङ् विषये खलु इदं कथयति उवङाभावे सवर्णदीर्घे रूपम् इति भावः नाम इदानीम् उवङादेश एव न भवति तर्हि सवर्णदीर्घः भवति अतः ऊखतुः इति रूपं सिद्धं भवति बहुवचने ऊखुः इति च रूपं सिद्धं भवति सम्यक् अग्रे कथयति ननु ऊखतुः इत्यत्र ऊकारस्य सवर्णदीर्घसम्पन्नस्य एकादेशतया पूर्वान्तत्वेन अभ्याससम्बन्धित्वात् ह्रस्वः इति अभ्यासस्य अचः विधीयमानः ह्रस्वः प्राप्नोति इति आशङ्कते एवं खलु कथम् आशङ्कायाः अवसरः कः इति पुनः अवतरणिकावधानेन पठनीया ननु ऊखतुः इत्यत्र ऊकारस्य सवर्णदीर्घसम्पन्नस्य नाम ऊकारः यः वर्तते सवर्णदीर्घेणैव खलु सम्पन्नः वर्तते ऊख अतुस् इत्यवस्थायाम् एकादेशतया आम् योऽयमेकादेशः सः पूर्वस्यान्तवत् स्यात् तर्हि पूर्वः अत्र अभ्यासः वर्तते खलु कथयति तदेव
पूर्वान्तवद्भावेन अभ्याससम्बन्धित्वात् नाम पूर्वान्तवद्भावमाश्रित्य प्रकृते अभ्याससम्बन्धित्वम् अस्य भवति। ह्रस्वः इति अभ्यासस्य अचः नाम ह्रस्वः इत्यनेन अभ्यासस्य अचः ह्रस्वः स्यात् एवं खलु। विधीयमानः ह्रस्वः प्राप्नोति नाम ह्रस्वः अत्र प्राप्यते, तथा चेत् उखतुः इति रूपं स्यात्। परन्तु अपेक्षितं किम् ऊखतुः इत्येव तत्र कथयति इति आशङ्कते नाम इति आशङ्क्य कथयति। इह सवर्णदीर्घस्य मूले पश्यन्तु, इह सवर्णदीर्घस्य ग्रहणात् ह्रस्वः प्राप्तः न भवति इति। कुतः कथयति नाम इति न प्राप्तं भवति, कथं न नाम तस्य प्राप्तिः कथं भवति इति तु व्याख्यात्रा उक्तमेव खलु नाम पूर्वान्तवद्भावेन। परन्तु ह्रस्वः कुतः न प्राप्तः भवति इति चेत् तस्य समाधानमग्रे कथयति सकृत्प्रवृत्तत्वात् इति। तदेव कथयति व्याख्याता। अथ परिहरति न भवति इति नाम न भवति कुतः इत्यतः नाम कुतः न भवति इति चेत् कथयति सकृत्प्रवृत्तत्वात्। कुतः कथयति व्याख्याता कथयति तदेव उपपादयति नाम सकृत्प्रवृत्तत्वात् नाम किं कथयति आङ्गत्वात्। पश्यन्तु मूले आङ्गत्वात् हि पर्जन्यवल्लक्षणप्रवृत्त्या ह्रस्वे कृते ततो दीर्घः अवगम्यते। अत्र रहस्यमस्ति। पश्यन्तु बोधयन्नस्ति व्याख्याता सरलतया बोधयन्नस्ति। उखतु इत्यत्र इति स्थिते पर्जन्यवल्लक्षणप्रवृत्त्या अभ्यासहरस्वे सवर्णदीर्घे ऊखतु इति स्थितिः एवं खलु। नाम अभ्यासः यः तत्र वर्तते उ इति रूपः तस्य उ इत्यस्य यद्यपि सः ह्रस्वः एव तथापि पर्जन्यवल्लक्षणप्रवृत्त्यापि कार्याणि भवन्ति खलु। अतः पर्जन्यवल्लक्षणप्रवृत्तिरपि व्यर्था न एवं खलु। पर्जन्यवर्षणं तटे जायमानमस्ति, समुद्रे अपि जायमानमस्ति, जले अपि जायमानमस्ति अथवा नद्यामपि जायमानमस्ति चेत् नद्यां वर्षणं वृथा न, तर्हि एतादृशं प्रयोजनमस्ति यदस्माकं पुरतः उपस्थितं वर्तते एवं खलु। पश्यन्तु किं कथयति उखतु इति स्थिते पर्जन्यवल्लक्षणप्रवृत्त्या अभ्यासह्रस्वे नाम ह्रस्वस्य ह्रस्वविधानं क्रियते एवं खलु। सवर्णदीर्घे ऊखतु इति स्थितिः कथयति तत्र ऊकारस्य पुनः अभ्यासह्रस्वः न भवति नाम तदेव पूर्वान्तोदभावमाश्रित्य ह्रस्वः न भवति। कुतः लक्ष्ये लक्षणस्य सहृदेव प्रवृत्तिः इति न्यायादित्यर्थः इति एवं खलु। लक्ष्ये लक्षणं सहृदेव प्रवर्तते इति भावः अस्ति। क्व मूले यद् उक्तं तस्य वचनस्य कस्य सकृत्प्रवृत्तत्वात्। अभ्यासह्रस्वः एकवारं प्रवृत्तश्चेत् पुनः न प्रवर्तते। अतः पूर्वान्तवद्भावे सत्यपि प्रकृते पुनः अभ्यासह्रस्वः न भविष्यति। ऊखतुः इत्येव रूपम् अत्र भवति इत्युच्यते एवं खलु। अग्रे कथयति अत्र पुनः विचारः वर्तते। ननु वर्णमात्रापेक्षत्वेन अन्तरङ्गतया प्रथमं सवर्णदीर्घः एव स्यात् इति ह्रस्वस्य प्रथमं प्रवृत्तिः दुरुपपादा इत्यत आह नाम तदेव कथयति नाम वर्णमात्रापेक्षत्वेन अन्तरङ्गतया नाम वर्णस्य एव अपेक्षां करोति किं सवर्णदीर्घकार्यम् अथ तस्य अन्तरङ्गत्वं वर्तते कथयति अन्तरङ्गतया प्रथमं सवर्णदीर्घः एव स्यात् नाम सवर्णदीर्घः एव आदौ भवतु। ह्रस्वः इति विधानादपि पूर्वं सवर्णदीर्घः एव आदौ भवतु कथयति ह्रस्वस्य प्रथमं प्रवृत्तिः दुरुपपादा नाम ह्रस्वः प्रथमतया अत्र प्रवर्तेत इति वक्तुं न शक्यते। आदौ सवर्णदीर्घः एव वक्तव्यः अन्तरङ्गत्वात्। तदनन्तरं तत्र ह्रस्वः कर्तव्यः अतः उखतुः इति रूपम् उच्यताम् पूर्वान्तवद्भावमाश्रित्य इत्यत आह किमाह वारणादिति मूले पश्यन्तु वारणादाङ्गं बलीयः इति न्यायात्। वारणं कार्यं किं सवर्णदीर्घः, आङ्गं कार्यं किं ह्रस्वः इति एवं खलु। तत्र सवर्णदीर्घः षष्ठाध्याये अस्ति परन्तु
चतुर्थपादस्य आरम्भात् पूर्वमेव भवति। ह्रस्वः इति तु सप्तमाध्यायस्य चतुर्थे पादे भवति। अतः आङ्गं कार्यं ह्रस्वः इति वर्तते। तदेव कथयन्नस्ति। वारणादाङ्गं बलीयः, नाम वारणादपेक्षया आङ्गं कार्यं बलीयस्त्वं भजते। अतः अत्र पर्जन्यवल्लक्षणप्रवृत्त्यादौ ह्रस्वः एव वक्तव्यः, तदनन्तरं तस्य सवर्णदीर्घत्वं वाच्यम्। एवं खलु? कथयति तथा च अनया परिभाषया, कया परिभाषया? वारणादाङ्गं बलीयः इति। बहिरङ्गोऽपि ह्रस्वः एव प्रथमं प्रवर्तते इति भावः। अग्रे कथयति परत्वाच्चेति। यतोहि अकः सवर्णदीर्घः इति तस्य तत् पूर्वत्वं वर्तते, परत्वं तु ह्रस्वः इत्यस्य एव वर्तते। अतः तस्यैव अत्र प्रवृत्तिः स्यात्। एवं खलु? कथयति नन्विदम् अनुपपन्नं किं परत्वाच्च इति चिन्तयामि। अस्तु पश्यामः। उक्तरीत्या अन्तरङ्गं सवर्णदीर्घं प्रति ह्रस्वस्य परत्वकथन अनौचित्यादिति चेत् न। परत्वात् इति अपरकालप्राप्तिकत्वादित्यर्थः। अभ्यासविकारेषु परस्परं बाध्यबाधकाभावेन युगपदेव हलादिशेषे ह्रस्वे च कृते पश्चात् प्रवर्तमानस्य सवर्णदीर्घस्य पूर्वम् अन्तरङ्गं परं बहिरङ्गम् इति न्यायेन बहिरङ्गत्वादित्यलम्। एतत् पुनः पठामः। परत्वाच्च तत्र कारणद्वयमुक्तं खलु। वारणादाङ्गं बलीयः, एतावत् पर्यन्तस्तु विषयः स्पष्टः। नाम वारणं कार्यं सवर्णदीर्घः, आङ्गं कार्यं ह्रस्वः। अतः प्रकृते लक्ष्ये सकृदेव प्रवृत्तिः, सकृत्प्रवृत्तत्वात् इति यदुक्तं, तस्य यदि अत्र नियमस्य उपस्थितिः भवतु इति यदि इष्यते, तर्हि तत्र अस्माभिः तस्य नाम सवर्णदीर्घादपि पूर्वं ह्रस्वस्य प्रवृत्तिः दर्शनीया, तदनन्तरं सवर्णदीर्घः, तदनन्तरं तत्र पुनः ह्रस्वस्य प्रवृत्तिः भवितुं नार्हति। कुतः? लक्ष्ये लक्षणस्य सहृदेव प्रवृत्तत्वात् इत्युक्तमेव खलु। परन्तु तत्र द्वितीयं कारणमपि मूले उक्तम् इति न्यायात् परत्वाच्च। नाम तस्य सामान्यतया अर्थं यदि विविच्य कथयामः तर्हि परशास्त्रत्वं भजते ह्रस्वः, अतः सवर्णदीर्घादपि पूर्वं तस्य प्रवृत्तिः भवतु, तदनन्तरं सवर्णदीर्घो भवतु इति खलु उच्यते। तत्र उच्यते ननु इदम् अनुपपन्नं, नाम ह्रस्वः इत्यस्य आदौ प्रवृत्तिः कथम् इदं नोपपद्यते। कुतः नोपपद्यते? कथयति उक्तरीत्या अन्तरङ्गं सवर्णदीर्घं प्रति, अन्तरङ्गशास्त्रं यद् वर्तते सवर्णदीर्घविधायकं, ह्रस्वस्य परत्वकथन अनौचित्यात्। एवं खलु? ह्रस्वः परतः विद्यमानः अस्ति चेदपि अन्तरङ्गत्वं तु सवर्णदीर्घस्य प्रकृते वर्तते। एवं खलु? अन्तरङ्गत्वं तु सवर्णदीर्घस्य एव वर्तते। अतः कथं परत्वादित्युच्यते? मानव नाम परत्वात् एतस्य कथनस्य विषये एव उच्यमानमस्ति, नाम इदम् अनुपपन्नम् इति। इति चेत् न, यदि भवता एवम् उच्यते नाम परत्वात् इति तु अनुपपन्नं, नाम इदं न युज्यते, इदं कथनं न उच्यते, वारणादाङ्गं बलीयः इत्येव उच्यतां, परन्तु परत्वात् सवर्णदीर्घं प्रबाध्य ह्रस्वः प्रवर्तेत इति न उच्येत्, इति न वक्तव्यम्। यतोहि अन्तरङ्गशास्त्रं वर्तते दीर्घशास्त्रं, तत् परशास्त्रमपि प्रबाध्य आदौ प्रवर्तेत, ततः परं तत्र ह्रस्वस्य प्राप्तिः भवतु, नाम आदौ तु अस्य एव प्रवृत्तिः स्यात्। एवं खलु? अस्य नाम सवर्णदीर्घस्य एव। कुतः? अन्तरङ्गत्वात् इत्युच्यते। तत्र उच्यते इति चेत् न, तथा यदि भवता शङ्क्यते तथा न। कुतः? परत्वात् इति अपरकालप्राप्तिकत्वादित्यर्थः। आम्, नाम तत्र परत्वात् इत्यनेन भवता किम् अवगन्तव्यम्? अस्याः पङ्क्तेः इतोपि सरलतया व्याख्यानम् अग्रिमे पाठे करिष्यामि। अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। एवञ्च अस्माकं क्रमे भ्वादिप्रकरणस्यास्य अयम् ऊनसप्ततितमः पाठः अथवा नवषष्टितमः पाठः सम्पन्नतां गतः।